पञ्चवक्त्रां त्रिनयनामरुणां शुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणां शुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणां शुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणां शुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणां शुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणां शुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणां शुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणां शुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणां शुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणां शुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणां शुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणां शुकधारिणीं
दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षिसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणांशुकधारिणीं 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 दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां
नीलमेघसमप्रख्यां धूम्राक्षिसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणांशुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षिसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणांशुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षिसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणांशुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षिसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम् पञ्चवक्त्रां त्रिनयनामरुणांशुकधारिणीं दशहस्तां लसन्मुक्ताप्रायाभरणमण्डितां नीलमेघसमप्रख्यां धूम्राक्षिसदृशप्रभां नीलपुष्पस्रजोपेतां ध्यायेन्नीलपताकिनीम्